नमस्सर्वेभ्यः सुस्सायं च। अद्य गुणानां विषये पठामः। द्रव्यादिपदार्थविभाजकधर्मान् अनुसृत्य प्रथमं द्रव्यं प्रतिपाद्य द्वितीयं गुणम् अवतारयति। द्रव्यमाश्रित्य एव गुणानाम् अवस्थितिः। स्वातन्त्र्येण गुणानाम् अवस्थानं कुत्रचित् द्रष्टुं न शक्यते। गुणत्वजातियोगी गुणः इति गुणलक्षणम्। जातिमत्वे अचलनात्मकत्वे सति समवायिकारणरहितः चेति इति लक्षणान्तरम् अपि दृश्यते। सामान्यादिचतुष्टये जातिः नास्तीति जातिमत्वे इति पदात् तेभ्यः गुणस्य व्यावृत्तिः। अचलनात्मकत्वे सति इत्यनेन कर्मणां निरासः। समवायिकारणरहितः इत्यनेन समवायिकारणवतः द्रव्यात् गुणस्य भेदः स्पष्टतया सूचितः। गुणभेदाः रूपरसगन्धस्पर्शसङ्ख्यापरिमाणपृथक्त्वसंयोगविभागपरत्व अपरत्व गुरुत्व द्रवत्व स्नेह शब्दबुद्धिसुखदुःख इच्छाद्वेषप्रयत्न धर्म अधर्मसंस्काराः 24 गुणाः। रूपं रसः गन्धः स्पर्शः संख्या परिमाणं पृथक्त्वं संयोगः विभागः परत्वम् अपरत्वं गुरुत्वं द्रवत्वं स्नेहः शब्दः बुद्धिः सुखं दुःखम् इच्छा द्वेषः प्रयत्नः धर्मः अधर्मः संस्कारः इति गुणाः 24 सन्ति। रूपं चक्षुर्मात्रग्राह्यो गुणः रूपं तच्च शुक्लनीलपीतरक्तहरितकपिशचित्रभेदात् 7 पृथिवीजलतेजोवृत्ति तत्र पृथिव्यां 7 अभास्वरशुक्लं जले भास्वरशुक्लं तेजसि च। गुणेषु प्रथमतया संख्येयं भवति रूपं। रूपत्वजातिमत् चक्षुर्मात्रग्राह्यः गुणः रूपम् इति रूपस्य लक्षणान्तरमस्ति। रूपेषु शुक्लनीलपीतादिषु रूपं रूपम् इत्यनुवृत्ति प्रत्ययहेतुभूतं रूपत्वं जातिः सिद्ध्यति। तया सहितं रूपत्वजातिमत् इति प्रयोगः। यः गुणः केवलं चक्षुषा गृह्यते तद्रूपं। धर्माधर्मादौ अतिव्याप्तिवारणाय चक्षुर्ग्राह्यः इति पदम्। संख्यादौ अतिव्याप्तिवारणाय मात्रपदम्। रूपत्वसामान्यव्यवच्छेदार्थं गुण इति पदम्। येन इन्द्रियेण या व्यक्तिः गृह्यते तन्निष्ठा जातिः तदभावश्च तेनैव इन्द्रियेण गृह्यते इति नियमात् रूपत्वजातिरपि चक्षुर्मात्रग्राह्या। चित्ररूपस्य पृथक् रूपत्व अङ्गीकरणं व्यर्थमिति केचन पण्डिताः अभिप्रयन्ति, किन्तु तन्न साधु। रूपं व्याप्यवृत्तिधर्मः भवति। एकस्मिन् पदार्थे अनेकरूपाणाम् एकत्र अवस्थितिः न सम्भवेत्। अतः पृथक् रूपकल्पनम् आवश्यकम्। स्वसमानाधिकरण अत्यन्त अभाव प्रतियोगी धर्मः व्याप्यवृत्तिधर्मः।
अव्याप्यवृत्तिधर्मः तावत् वृक्षे अग्रे कपि संयोगः न मूले इति प्रतीत्यनुसारेण संयोगरूपधर्मस्य द्रव्ये भावत्वम् अभावत्वं च वर्तत एव इत्युदाहरणेन सूच्यः भवति। चित्ररूपस्य अनङ्गीकारे भिन्नभिन्नरूपाणाम् एकस्मिन् पटे व्याप्यवृत्तित्वा असम्भवात् वस्त्रस्य ज्ञानं न कदापि भवेत्। अतः पटस्योपलब्धये चित्रमिति पृथक् रूपम् अङ्गीकरणीयमेव। रसः रसनाग्राह्यः गुणः रसः स च मधुर अम्ल लवण कटु कषाय तिक्तभेदात् षड्विधः। पृथ्वीजलवृत्तिः तत्र पृथिव्यां षड्विधः जले मधुर एव। रसनेन्द्रियस्य जिह्वायाः एव ग्रहणयोग्यः गुणः भवति रसः। पृथिव्यां षण्णां रसानां वर्तनं जले मधुरस्य मात्रं वर्तनं च। केचन चित्रमिति सप्तमं रसं च अङ्गीकुर्वन्ति। गन्धः घ्राणग्राह्यः गुणः गन्धः सः द्विविधः सुरभिः असुरभिश्च। पृथिवीमात्रवृत्तिः घ्राणेन्द्रियेण ग्राह्यः गुणः गन्धः। अत्र उक्ते लक्षणे गन्धत्वे सामान्ये अतिव्याप्तिः स्यात्। अतः गन्धत्वजातियोगी घ्राणग्राह्यः गुणः गन्धः इति लक्षणं वरं स्यात्। पृथिवीमात्रवृत्तेः अस्य गुणस्य सुगन्धः दुर्गन्धः इति द्वैविध्यमेव मन्यन्ते। स्पर्शः त्वगिन्द्रियमात्रग्राह्यो गुणः स्पर्शः स च त्रिविधः शीत उष्ण अनुष्णाशीतभेदात्। पृथिव्यप्तेजो वायुवृत्तिः तत्र शीतः जले उष्णः तेजसि अनुष्णाशीतः पृथिवीवायोः। रूपादिचतुष्टयं पृथिव्यां पाकजमनित्यं च अन्यत्र अपाकजं नित्यम् अनित्यं च। नित्यगतं नित्यम् अनित्यगतम् अनित्यम्। इन्द्रियेषु पञ्चसु स्पर्शनेन यः गुणः गृह्यते सः स्पर्शः। स्पर्शत्वजातियोगी स्पर्शनमात्रग्राह्यः गुणः स्पर्शः इति लक्षणान्तरमपि दृश्यते। रूपरसगन्धस्पर्शाः पाकजाः अपाकजाश्च सन्ति। रूपरसादयः सर्वे पाकजाः अनित्याः एव। अपाकजाः नित्याः अनित्याः च भवन्ति। परमाणुगताः नित्याः कार्यगताः अनित्याश्च। पृथिव्यां यथा उष्णसंयोगे सति तदीयगुणानां परिणामो दृश्यते तथा जलतेजो वायुषु न दृश्यते। उष्णसंयोगेन जलवायोः उष्णत्वोपलब्धिः सम्भवत्येव। परन्तु इयम् उष्णता वस्तुतः जलवायोः न भवति, किन्तु ताभ्यां सहवर्ति तेजस एव भवति। संख्या एकत्वादिव्यवहारहेतुः संख्या सा नवद्रव्यवृत्तिः एकत्वादिपरार्थपर्यन्ता। एकत्वं नित्यम् अनित्यं च। नित्यगतं नित्यम् अनित्यगतम् अनित्यम्। द्वित्वादिकं तु सर्वत्र अनित्यमेव। संख्याबोधविषये पण्डितानां मध्ये मतभेदाः सन्ति। द्वित्वं न केवलम् अपेक्षाबुद्धिज्ञाप्यं किन्तु
अपक्षाबुद्धिज्ञाप्यं किन्तु तज्जन्यमपि अनेकैकत्वबुद्धिः या सापेक्षा बुद्धिः उच्यते। अग्रस्थं पृथक् वस्तुद्वयं दृष्ट्वा प्रथमं तौ पृथक् पृथक् इत्येव गणनीयौ भवतः। एवं पृथक्तया दृग्विषयौ द्वौ एकद्वित्वस्य ज्ञानम् उत्पादयतः। एवं द्वित्वज्ञानं जायते। अस्य क्रमः एव निर्दिष्टः भवति। तत्र प्रथमम् इन्द्रियार्थसन्निकर्षः, तस्मात् एकत्वसामान्यज्ञानं, ततः अपेक्षाबुद्धिः, ततः द्वित्वोत्पत्तिः, ततः द्वित्वसामान्यज्ञानं, तस्मात् द्वित्वज्ञानं, ततः संस्कारः इति। परिमाणं मानव्यवहार असाधारणकारणं परिमाणं। नवद्रव्यवृत्ति तच्चतुर्विधम् अणु महत् दीर्घं ह्रस्वं चेति। सूक्ष्मात् सूक्ष्मतरः परमाणुः, तस्य सूक्ष्मता पारिमाण्डल्यम् इत्यभिधीयते। द्व्यणुकं मध्यमाणुत्वस्य उदाहरणम्। विभुत्वस्य अथवा परममहत्त्वस्य उदाहरणम् आकाशः। दृग्गोचराः सर्वे पदार्थाः मध्यममहत्त्वस्य उदाहरणं भजन्ते। ह्रस्वत्वं दीर्घत्वं च क्रमशः अणुत्वमहत्त्वयोरन्तर्भवतः इति केषाञ्चिन्मतम्। परिमाणस्यापि नित्यानित्यभेदो वर्तते। विभुत्वं पारिमाण्डल्यं च नित्यपरिमाणत्वेन व्यवह्रियते। अन्यत् सर्वम् अनित्यमेव। अनित्यपरिमाणस्यापि संख्याजन्यं, परिमाणजन्यं, प्रचयजन्यम् इति त्रैविध्यमस्ति। पृथक्त्वं पृथक् व्यवहार असाधारणकारणं पृथक्त्वं। सर्वद्रव्यवृत्ति इदम् अस्मात् पृथक् इति व्यवहारकारणं पृथक्त्वं सर्वद्रव्येषु वर्तते। पृथक्त्वस्य अन्योन्याभावस्य च मिथः भेदः वर्तते। अन्योन्याभावेन घटः पटो न इत्येव ज्ञानं जायते, किन्तु घटः पटात् पृथक् इत्येवं रूपेण घटस्य पटात् पृथक्त्वं विशिष्य पृथक्त्वेनैव सूच्यते। पृथक्त्वमेव प्रत्येकपदार्थस्य पृथक्सत्तावत्वं सूचयति। अन्योन्याभावेन केवलं भेदज्ञानमेव जायते। संयोगः संयुक्तव्यवहारहेतुः संयोगः सर्वद्रव्यवृत्तिः। न्यायशास्त्रे संयोगगुणस्य प्राधान्यं महत्। सृष्ट्यादौ परमाणुद्वयसंयोगेनैव क्रिया आरभ्यते। अस्मिन् लोके ये पदार्थाः व्यवहारविषयाः ते सर्वे अनेक अवयवानां परस्परसंयोगेनैव जाताः इति वस्तु अनिषेध्यमेव। संयोगः अव्याप्यवृत्ति भवति, अर्थात् स यत्र जायते तत्र अंशमात्रं व्याप्य वर्तते। आश्रये विनष्टे संयोगस्यापि नाशः। विभागः संयोगनाशकः गुणः विभागः सर्वद्रव्यवृत्तिः। संयोगः इव प्रधानः गुण एव विभागोऽपि। संयोगस्यैव विभागस्यापि सत्ता वर्तते। विभागेन संयोगस्य नाशः अपि भवति। संयोगनाशको गुणो विभागः इति कथनेन विभागस्य गुणत्वमेव न क्रियावत्वम्। तत्र आदौ विभजनप्रक्रिया
വിഭജനക്രിയാ തതഃ വിഭാഗः അനന്തരം പൂർവദേശസംയോഗനാശः അന്തെ അപരദേശസംയോഗः ച. एवं विभागः संयोगनाशस्य कारणं भवति, न स्वयं संयोगनाशः. परत्वापरत्वे परापरव्यवहार असाधारणकारणे परत्वापरत्वे पृथिव्यादिचतुष्टयमनोवर्तिनि ते च द्विविधे धिकृते कालकृते चेति दूरस्थे धिकृतं परत्वं समीपस्थे धिकृतम् अपरत्वं ज्येष्ठे कालकृतं परत्वं कनिष्ठे कालकृतम् अपरत्वं. परत्वापरत्वे पृथिव्यादिमूर्तद्रव्येषु वर्तेते मनसः अपि मूर्तत्वात् तत्रापि धिकृतं परत्वम् अपरत्वं च वर्तते. मनसः नित्यत्वात् कालकृतं परत्वम् अपरत्वं च तत्र नास्ति. आकाशकालदिगात्मसु तेषां नित्यत्वात् अमूर्तत्वात् च परत्वम् अपरत्वं वा न वर्तते. इतोपि गुणाः सन्ति, तद् अग्रिमकक्षायां तेषां विषये पठामः. धन्यवादः.